आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा प्रथमं मुख्याः वार्ताः राजनाथ सिंह त्रिदिवसीय यात्रायां मास्को नगर्यै प्रस्थानम् अकरोत् शंघाई सहयोग संघटनस्य रक्षामन्त्रिणा उपवेशने भागं ग्रहणाय भारतस्य चीनस्य च मध्ये शीर्ष सैन्याधिकारी स्तरस्य उपवेशनम् पूर्वीय लद्दाखस्य चुशुल क्षेत्रे प्रचलत् अस्ति। कोविड ऊनविंशतेः स्वस्थीभूतामिति 77% अस्ति। कोल इंडिया समवायः 23-2000 ख्रीष्टाब्दात् 24-2000 यावत् 500 परियोजनासु 1.22 लक्ष कोटि रूप्यकाणां निवेशं करिष्यति। अद्य विश्व नारिकेल दिवसः वर्तते। इदानीं वार्ताः विस्तरेण। रक्षामंत्री राजनाथ सिंह रूसस्य त्रिदिवसीय यात्रायै अद्य प्रातः मास्को नगरं प्रस्थानं कृतवान्। अस्मिन् अवसरे सः शंघाई सहयोग संघटनस्य महत्वपूर्णे उपवेशने भागं गृहीतवान्। अस्मिन् उपवेशने क्षेत्रीय सुरक्षा परिदृश्ये विचार विमर्शः भवितुम् आशा विद्यते। ध्येयम् अत्र यत् शंघाई सहयोग संघटनस्य समूहे भारत रूस चीन कजाकिस्तान तजाकिस्तान उज्बेकिस्तान पाकिस्तान सदृशाः देशाः सम्मिलिताः सन्ति। अधिकारिभिः सूचितं यत् शंघाई सहयोग संघटनस्य रक्षामन्त्रिणाम् उपवेशने भागग्रहणम् अतिरिच्य रूस देशस्य समकक्षेण सर्गेई शोइगु रक्षामन्त्रिणा अन्यैश्च शीर्ष सैन्य अधिकारिभिः सह वार्ता विधास्यते। अस्याः वार्तायाः उद्देश्यं रक्षा विक्रय कार्यक्रमस्य कार्यान्वयने शीघ्रता अस्ति। शंघाई सहयोग संघटनस्य रक्षामन्त्रिणाम् उपवेशनम् अस्मिन् समये भवति यदा अस्य द्वौ सदस्य देशौ भारतस्य चीनस्य च मध्ये पूर्वीय लद्दाखे सीमा गतिरोधः प्रवर्तते। चीनस्य रक्षामन्त्रिणः वेई फेंघे सैन्य प्रमुखस्य शंघाई सहयोग संघटनस्य उपवेशने भागं ग्रहीतुम् आशा प्रकटिता। वार्ताहरेण सूचितं यत् जून मासस्य अनन्तरं असौ श्री सिंह मास्को नगरस्य द्वितीया यात्रा विद्यते। रूसदेशः अस्य मासस्य 10 दिनांके शंघाई सहयोग संघटनस्य विदेशमन्त्रिणाम् उपवेशने भागं ग्रहीतुं विदेशमन्त्रिणं डॉ एस जयशंकरं अपि आमन्त्रितवान्। चीनस्य भारतस्य च मध्ये शीर्ष सैन्य अधिकारिणां स्तरीया वार्ता पूर्वीय लद्दाखस्य चुशुल क्षेत्रे प्रचलन्ति। शीर्ष सैन्य अधिकारिणां स्तरीयोपवेशनं लद्दाखस्य चुशुल नगरे प्रचलति। उभयोः देशयोः मध्ये तृतीयं उपवेशनं अगस्त मासस्य 29-31 दिनांकेषु दक्षिण पैगोंग जलह्रद क्षेत्रे उग्ररूपेण जातम्। उपवेशनं चीन पक्षतः अनुरोधे आयोजितम् आसीत्। देशे साम्प्रतं महामारीतः मुक्तिम् आप्तवतां प्रतिशतता प्रवर्ध्य 77% अंकिता गता। इत्थम् अद्यावधि चिकित्सावकाशं गताः 29 विषाणुग्रस्ताः। विगतासु 24 होरासु 26.26 संक्रमिताः स्वास्थ्यलाभम् अवाप्य गृहं प्रत्यावर्तिताः। स्वास्थ्यमन्त्रालयेन सविक्षशेषं विज्ञापयत् यत् संक्रमणप्रकरणेषु प्रत्यहने परिलक्ष्यमाणः परिष्कारः सकारात्मकतां द्योतयति। मन्त्रालयेन उक्तं यत् आधिक्येन कोरोनापरीक्षणम् अथ यथोचित उपचाराः ही कारणं स्वस्थतामिति ही वरिवर्धते मृत्युमितिश्च अपक्षीयते। गते नक्तदिवसे
संक्रमणस्य नूतनानि प्रकरणानि पुष्टिंगतानि एवं आहत्य देशे भूयोपि पञ्चशताधिक नवषष्टि सहस्रोत्तर सप्तत्रिंशत् संख्याकानि कोरोना प्रकरणानि संवृत्तानि। तत्रैव विगते अहोरात्रे पञ्चचत्वारिंशत् अधिक सहस्रं कोरोना पीडिताः परलोकं गतः। कूल इंडिया समवायः त्रयोविंशति उत्तर द्विसहस्र ख्रीष्टाब्द कूल इंडिया समवायः त्रयोविंशत्युत्तर द्विसहस्र ख्रीष्टाब्दात् चतुर्विंशत्युत्तर द्विसहस्रं यावत् पञ्चशत परियोजनासु 1.22 लक्षकोटिरूप्यकाणां निवेशं करिष्यति। कोल इंडिया लिमिटेड इति समवायः देशे कृष्णांगार सम्बद्धानां परियोजनानां विकासाय 22 सहस्रोत्तर 1 लक्षकोटि मुद्रायाः निवेशं करिष्यति। अत्र कृष्णांगार निष्कासनम् आधारभूत संरचना परियोजना विकासः अन्वेषण स्वच्छ कृष्णांगार प्रौद्योगिकीय सम्बद्धानां प्रायः भूयोपि 500 संख्यकानां परियोजनानां विकासः भविता। निवेशस्य लक्ष्यं कृष्णांगार क्षेत्रे आत्मनिर्भरं भारतं विनिर्माणं विद्यते। CIL द्वारा आयोजितं हितधारकाणां उपवेशनं संबोधयन् कृष्णांगार खाद्यान्न मंत्री प्रहलाद जोशी प्रावोचत् यत् सर्वेषाम् अपि सम्बद्धानां हितधारकाणां कार्यं परियोजनायां समागतं संदेह निवारणं तन्न्यूनीकरणं च भविष्यति। एतस्मिन् दिशि नियतानि कार्याणि सजवं विधास्यन्ते। अद्य विश्व नारिकेल दिवसः परिपाल्यते। एतद् दिवसस्य आयोजनस्य उद्देश्यं नारिकेलस्य उपयोगितां तल्लाभं च आलक्ष्य जगज्जागरणं वर्तते। दिवसः अयं विशेषतः एशिया महाद्वीपस्य नारिकेल उत्पादकैः प्रशांत क्षेत्रस्थैः देशैः आमान्यते, यतो हि एशिया प्रशांत नारिकेल समुदाय नाम्ना स्थापितः समूहः एव नारिकेल उत्पादनं विधाय अधिविश्वं वर्तते। एतत् प्रापण उत्तरदायित्वं निभालयति। सर्वादौ नारिकेल दिवसस्य आयोजनं 9 उत्तर 2000 तमे ख्रीष्टाब्दे समारब्धमस्ति। एष एव दिनांकः EPCC अर्थात् एशिया प्रशांत क्षेत्र नारिकेल समुदायस्य स्थापना दिवसत्वेन अपि अभिज्ञायते। ऐषमः नारिकेल दिवसस्य मुख्यः विषयः विश्व संरक्षणाय नारिकेल क्षेत्रे निवेशः इति विद्यते। भारते केरल राज्यं सर्वाधिकं नारिकेल उत्पादनं करोति। द्वितीयं नारिकेलोत्पादकं राज्यं तमिलनाडुः अथ च तृतीयं समानं समाचरत् राज्यं वर्तते कर्णाटक प्रदेशः। ध्येयमस्ति यत् देशे नेशनल कोकोनट बोर्ड इति राष्ट्रिय नारिकेल मण्डलस्य स्थापना विहिता अस्ति। मण्डलस्य कार्यं भारते नारिकेल सम्बद्धानां सकल गतिविधिना मूल्य निर्धारणं नियमनं सुचारुतया तत्संचालनं चापि वर्तते। साम्प्रतं नारिकेलद्वारा हस्तनिर्मितानां वस्तूनां संवर्धनं हि प्रशासनस्य प्रमुखं कार्यं विद्यते। अन्ते पुनरेकवारं मुख्यः वार्ताः। राजनाथ सिंह त्रिदिवसीय यात्रायां मास्को नगरे प्रस्थानम् अकरोत्। शंघाई सहयोग संघटनस्य रक्षा मंत्रिणां उपवेशने भागं ग्रहणाय भारतस्य चीनस्य च मध्ये शीर्ष सैन्याधिकारी स्तरस्य उपवेशनं पूर्वीय लद्दाख चुशुल क्षेत्रे प्रचलत् अस्ति। कोविड 19 स्वस्थीभूतामिति 77% अस्ति। अद्य विश्व नारिकेल दिवसः अस्ति इति वार्ताः।